अथ रुद्राभिषेकस्तोत्र ॐ नमो भवाय शरवाय रुद्राय वरदाय च पशूनां पदजे नित्यम् उग्राय च कपरदिने महादेवाय भीमाय त्र्यम्बकाय शिवाय च ईशानाय मखघ्नाय नमस्ते मखघातिने कुमारगुरुवे नित्यं नीलग्रीवाय वेदसे विलोहिताय धूम्राय व्याधिने न पराजिते नित्यं नीलशिखण्डाय शूलिने दिव्यचक्षुषे हन्त्रे गोप्त्रे त्रिनेत्राय व्याधाय च सुरेतसे अचिन्त्यायाम्बिका भर्त्रे सर्वदेवस्तुताय च वृषभध्वजाय मुण्डाय जटिने ब्रह्मचारिणे तप्तमानाय सटिले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्यतिष्ठते नमो नमस्ते सत्याय भूतानां प्रभवे नमः पञ्चवक्त्राय शरवाय शङ्कराय शिवाय च नमोऽस्तुवाचस्पदजे प्रजानां पदजे नमः नमो विश्वस्य पदजे महतां पतजे नमः नमः सहस्रशीर्षाय सहस्रभुजमन्यवे सहस्रनेत्रे पादाय नमः साङ्ख्याय कर्मणे नमो हिरण्यवर्णाय हिरण्यकवचाय च भुक्तानुकम्पि नित्यं सिध्यतां नो वरः प्रभो एवं स्तुत्वा महादेवं वासुदेवाः सहार्जुनः प्रसादयामासभवं तदा शस्त्रोपलब्धये ॐ तस्यति शिवार्पणम्